रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहिता निशाचरचमूः रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्. Am I audible? आम्. Pranam. Om Shri Paramatmane Namaha. Atha Prathamodhyayaha Arjuna Vishada Yogaha Dhritarashtra Uvacha Dharmakshetre Kurukshetre Samaveta Yuyutsavaha Mamakaः पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्य महतीं चमूं व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुद्धानो विराटश्च द्रुपदश्च महारथाः भगिनी महारथः महारथः दृष्टकेतुश्चेकितानः काशीराजाश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युद्धामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं
तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पनवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवतु ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं कृषिकेशः देवदत्तं धनञ्जयः पौन्द्रं दध्मौ महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दध्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः हृषीकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत यावदेतानिरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्
भीष्मद्रोण प्रमुखतः सर्वेषां च मीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भगिनी महीक्षिताम् महीक्षिताम् उवाच don't stress that ta it is a महीक्षिताम् महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरून् इति तत्रा पश्यत् स्थितान् पार्थः पितृनथ पितामहान् पितृनथ पितृनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् वस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नः राज्यं भोगास् सुखानि च तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः स्वशुराः पौत्राः शालाः सम्बन्धिनस्तथा एतान् न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु महीकृते निहत्य धार्तराष्ट्रान्नाः का प्रीतिः स्यात् जनार्दन धार्तराष्ट्रान्नः धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैताना ततायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा
भूत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मो विभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टाषु वार्ष्णेय जायते वर्णसङ्करः दुष्टासु भगिनी दुष्टासु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेटैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुम अहो बत महत् पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनम् उद्यताः भगिनी स्वजनमुद्यताः हन्तुं स्वजनमुद्यताः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वार्जुनः संख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। प्रणाम। बहु समीचीनं भगिनी, wonderful. Recitation was really perfect. Only one thing. Okay. So Mahapranas, you are stressing it correctly, but in some rare places there are some mistakes. So like pradadmatuhu, dadmatuhu. So the first the
I think I have the shloka. Just a second. Pradad. Here. Divyau Shankau Pradadmatuhu. So the first the is a Alpa Prana and the second the, that half the is a Mahaprana. So I heard it like Pradadmatuhu. The first the should not be stressed. It's just a minor mistake, no problem in that. I will correct. So it is Pradadmatuhu and Tani Bodha. Okay. I think it is a sixth shloka. Tani Bodha Tijottama. Here, seventh shloka. Tani, I heard it like Tani Bodha. The first, this Bo was stressed. Okay. In some places only, but it's okay. Like Yudhishthiraha. The T, I didn't hear it. Yudhishthiraha. Then Vepatushcha. Just in, I think, only these 4 places. Others, I think you didn't make any mistakes, so it's not a problem. And Bhagini, can you recite the third shloka, second line? Vyudham Drupada. Pashyaitam Panduputraanam Acharya Mahatim Chamum Vyudham Drupada Putrena Tava Shishyena Dhimata. Uttamam. First I heard it like Vyudham. I heard it like da, but now it is correct. Vyudham Drupada. Okay. And 21st shloka, second line. Senayor Ubhayor Madhye. Senayor Ubhayor Madhye Ratham Stapaya Mechyuta. Bhagini, here it, I think it is splitted as Senayoho, then Ubhayor, like that. Senayoho. So we can't split it like Senayor Ubhayorapi. So continuously we need to say Senayor Ubhayor Madhye. Bahu Samichinam. Otherwise, it was really nice, Bhagini. Thank you. All blessings from you, Janani. Thank you, Bhagini. And can you recite only this shloka 27th first line? Sorry. Okay, sure. My pleasure. Okay. Swashuran suhrudaschaiva senayorubhayorapi tan samikshya sa kaunteyah sarvan bandhuna vasthitan. Bhagini, I'm not able to hear it properly. Are you saying it as... is it? Are you saying it as Swashuran or Shwashuran? Shwashuran. Then it is correct. I heard it like Swashuran. So but it's correct only, Bhagini. Shwashuran Suhrudaschaiva. It was really nice, Bhagini. Recitation, pronunciation, Visargam pronunciation was perfect. No Thank mistakes so in that. Sure. Dhanyavadaha. I'll take the inputs and practice. Pranam. Pranam. Pranam.